श्री नमः जय श्री राम श्रीरा पीतं वासोवसानम् नवकमलबलस्पर्धिनेत्रं प्रसङ्ग रितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् एक अक्षरं मुसा महापाद ्राज्ञम् पापे सर्वकामिना शिरोमीरा भव पातु भागं दशरथात्मजः तौ

न दृष्टुमपि लक्षा ते रक्षितम् रामनामाभि रामेति राम ये तस्य करस्ता सर्वसिद्धेत वज्रव्यञ्जननामेदं यो रां कवचं सर्वत्र लभते जय मङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षापि माहनः तथा लिखितवान् प्राप्तः प्रबुद्धो बुध कौशिकः श्रीमान् सन्प्रभरूपसम्पन्नौ सुकुमार महाबलौ पुण्डरीकनिशालाक्षौ चिरकृष्णाजिना परौ फलमूलाशिनौ दातौ तापसौ रङ्गचारिणौ पुत्रो दशरौ सेतौ ध्यातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्पानां श्रेष्ठौ सर्वधनुष्मता रक्षः कुलनिधन्तारौ प्राये दानो रघोत्तमः आप्तसज्जधनुषा विशुस्पृशा वक्षयाशुगनिसन्नसन्दिनौ रक्षणाय मम रामलक्ष्मणाय वग्रतः पथि सदैव गच्छताम् सन्नद्ध कवची खडगी चापबादधरो वा गच्छन्मनोरथोऽस्माकं रामं पातु स लक्ष्मण रामं तुवादलक्षाम पद्माक्षं पीतवाससं स्तुवन्ति नाम देव्यै न ते संसारणो नराः रामं लक्ष्मणं पूर्वज प्रभुवरं सीतापतिं सुन्दरं काकुत्स्यं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रम् सत्यसन्धं दशरथकमया श्यामलं श्यामलं प्रतिं वन्दे लोकाभिराम रामाय राघुवङ्गमाय रामभ्राय रामचन्द्राय वेधसे रघुनाथाय नाय सीतायाः पत्रे नमः श्रीराम राम रमण श्रीराम रामरणीराम राम राम राम, राम, राम शरणं भव राम राम माता राम पद्पिता रामचन्द्र स्वामी राम वत्सखा रामचन्द्र सर्वस्वते रामचन्द्रो दयाल नान्यं जाने नैव ना जाने न जाने श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गुणामि श्रीरामचन्द्रचरणो शिरसानामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता स्वामी रामो नान्यं जाने नैव जाने जनदात्मजा पुरतो मारुतिर्यस्य तं वन्देत्रं नन्दनं लोकाभिराम रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथ कारुण्यरूपं कातरन्दम् श्रीरामचन्द्रं शरणं करो पातात्मजं वानर युद्धमुख्यम् श्रीरामदूतं शरणं प्रपद्य कुजदूतं राम रामेति मधुरं मधुराक्षरम् आलुनकविता शाखा वन्दे वाल्मीकि कोकिलम् आपदा परहर्तार दातार सर्वसम्पदा भर्जनं भवबीजाना अर्जनं सुखसम्पदा तर्जनं यवदुक्ता राम रामेधिगर्जनम् रामो राजमति सदा विजयते रामं रमेशं भजे रामे नार्य तादृशा च रचते रामायणस्मै नमः रामान्नास्ति परायणं परकरं रामस्य दास्यो स्मः रामे चित्तलयास्मि सहस्रनाम रामनामो रामनामोपरामेव इति श्री श्रीराम रक्षा स्तोत्रमन्त्रस्य सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्ति श्री